अन्नपातेन्नस्य नो देशणमेमस्याश्वमेनः प्रप्रदातारन्तारेख ऊर्जन्नो देहि द्विपादे चाध्वपादे चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्री मन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुद्रां प्रादर्श ग्रासमुद्रायां ऋतन्त्वा सत्येन परिसिञ्चामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पाणिं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वकर्मस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय।